ॐ स्वादिष्ठया मदिष्ठया पवस्वसो मधारया इन्द्राय पातवे सुतः रक्षोहा विश्वचर्षणिरभिजो निमजोहतम् द्रुणा सधस्थमासदत् वरिबोधातमो भवमंहिष्ठो वृत्रहन्तमः परशिराधो मघोनाम् अभ्यर्षमहानां देवानां वीतिमन्धसा अभिवाजमुतश्रवाः त्वामच्छा आचरामसि तदिदर्थं दिवे दिवे इन्दोत्वेन आशसाः पुनाति ते परिसृतं सोमं सूर्यस्य दुहिता वारेण शश्वतातना तमीमण्वीः समर्य आगृह्णन्ति जोषणो दश स्वसारः पार्ये दिवि तमीं हिन्वन्तग्रुबोधमन्ति बाकुरन्धृतिम् त्रिधातु वारणं मधु अभी ईममघ्न्या उत श्रीणन्ति धेनवः सोममिन्द्राय पातवे अस्येदिन्द्रोपतेष्वा विश्वा वृत्राणि जिघ्नते शूरो मघा च मंहते पवस्पते भवीरति पवित्रं सोमरं ह्या इन्द्रमिन्दो वृषापिष आपत्यस्वमहिप्सरो वृषेन्दोद्युम्नवत्तमः आयोनिं सदः अधुक्षतप्रियं मधुधारा सुतस्य वेधसाः अपोवसिष्ठसुक्रतुः महान्तं त्वा महीरं वापो अर्षन्ति सिन्धवः यद्गोभिर्वासयिष्यसे समुद्रो अप्सु मामृते विष्टम्भो धरुणो दिवः सोमः पवित्रे अस्मयुः अचिक्रदत्वृषा हरिर्महान् मित्रो न दर्शतः संसूर्येण रोचते गिरस्त इन्द ओजसामर्मृज्यन्ते अपस्युवाः याभिर्मदाय शुम्भसे तन्त्वा मदाय घृष्वय उलोककृत्नुमीमहे तव प्रशस्तयो महीः अस्मभ्यमिन्दविन्द्रजुर्मध्वः पवस्वधारया पर्जन्यो वृष्टिमान् इव घोषा इन्दो नृषा अस्य श्वसा वाजसा उत आत्मा यज्ञस्य पूर्व्यः एष देवो अमर्त्यः पर्णवीरिव दीयति अभिद्रोणान्यासदम् एष देवो विपाकृतो तिह्वरांसि धावति पवमानो अदाभ्यः एष देवो विपन्युभिः पवमानरतायुभिः हरिर्वाजाय मृज्यते एष विश्वा निवार्याशूरो जिन्निवसत्वभिः पवमानस्ति शासति। एष देवो रथर्यति पवमानो दशस्यति। आविष्कृणोति वग्वनुम्। एष विप्रैरभिष्टुतोपो देवो विगाहते। दधद्रत्नानि दाशुषे। एष दिवं विधावति तिरो रजांसि धारया। पवमानः कनिक्रदत्। एष दिवं व्यासरत्तिरो रजांस्यस्मृतः। पवमानस्वध्वरः। एष प्रत्नेन जन्मना देवो देवेभ्यः सुतः। हरिः पवित्रे अर्षति। एष उस्य पुरुव्रतो दज्ञानो जनयन्निषाः। धारया पवते सुतः। सना च सोमजेषि च पवमानमहिश्रवाः। अथा नो वस्य संस्कृधि। सना ज्योतिः सना स्वा अर्विश्वा च सोमसौभगा। अथा नो वस्य संस्कृधि। सना दक्षमुतक्रतुमपसो ममृधो जहि। अथा नो वस्य संस्कृधि। पवीतारः पुनीतनसो ममिन्द्राय पातवे। अथा नो वस्य संस्कृधि। त्वं सूर्येण आभज तव क्रत्वा तवोतिभिः। अथा नो वस्य संस्कृधि। तव क्रत्वा तवोतिभिर्ज्योक्पश्येम सूर्यम्। अथा नो वस्य संस्कृधि। अभ्यर्षस्वायुधसो मद्विबर्हसं रजिम्। अथा नो वस्य संस्कृधि। अभ्या अर्षानपच्युतो रजिं समत्सु सासहिः। अथा नो वस्य संस्कृधि। त्वां यज्ञैरविवृधन् पवमानविधर्मणि। अथा नो वस्य संस्कृधि। रजिन्नश्चित्रमश्विनमिन्दो विश्वायुमाभर। अथा नो वस्य संस्कृधि। समिद्धो विश्वतस्पतिः पवमानो विराजति। प्रीणन् वृषाकनिक्रदत्। तनो नपात् पवमानः शृङ्गे शिशानो अर्षति। अन्तरिक्षेण रारजत्। ईळेन्यः पवमानो रजिर्विराजति द्युमान्। मधोर्धाराभिरोजसा। बर्हिः प्राचीनमोजसा पवमानस्तृणन् हरिः। देवेषु देव ईयते। उदातैर्जिहते बृहद्वारो देवीर्हिरण्ययीः। पवमानेन सुष्टुताः। सुशिल्पे बृहती मही पवमानो वृषण्यति। नक्तोषासा न दर्शते। उभा देवानृचक्षसा होता आरादैव्याहुवे। पवमान इन्द्रो वृषा। भारती पवमानस्य सरस्वतीळा मही। इमन्नो यज्ञमागमन्तिस्रो देवीः सुपेशसः। त्वष्टारमग्रजां गोपां पुरोजावानमाहुवे। इन्दुरिन्द्रो वृषा हरिः पवमानः प्रजापतिः। वनस्पतिं पवमानमध्वा समङ्धिधारया। सहस्रवलशं हरितं भ्राजमानं हिरण्ययम्। विश्वे देवा स्वाहा आकृतिं पवमानस्यागता। वायुर्बृहस्पतिः सूर्योऽग्निरिन्द्रः सजोषसः। मन्द्रया सोमधारया वृषा पवस्वदेवयुः। अव्यो वारेष्वस्मयुः। अभित्यं मत्यं मदमिन्दविन्द्र इति क्षरा। अभिवाजिनो अर्पतः। अभित्यं पूर्व्यं मदं सुबानो अर्ष पवित्र। अभिवाजमुतश्रवाः। अनुद्रप्सास इन्दव आपो न प्रवता आसरन्। पुनाना इन्द्रमाशता। यमत्यमिव वाजिनं मृजन्ति जोषणो दश। वने क्रीडन्तमत्यविम्। तङ्गोभिर्वृषणं रसं वदाय देववीतये। सुतं भराय संसृज। देवो देवाय धारयेन्द्राय पवते सुतः। पयो यतस्य पीपयत्। आत्मा यज्ञस्य रंह्या सुष्वाणः पवते सुतः। प्रत्नन्निपाति काव्यम्। एवा पुनान इन्द्रजुर्मदं मदिष्ठवीतये। गुहा चित्तधिषे गिराः। असृग्रमिन्दवः पथा धर्मन्धृतस्य सुश्रियाः। विदाना अस्य योजनम्। प्रधारा मध्वो अग्रियो महीरपो विगाहते। हविर्हविष्वन्द्याः। प्रयुजो वाचो अग्रियो वृषावचक्रदत्वने। सद्माभिसत्यो अध्वरः। परियत्काव्या कविर्नृम्णावसा नो अर्षति। स्वर्वाजीसि शासति। पवमानो अभिस्पृधो विशो राजे एव सीदति। यदि वृण्वन्ति वेधसाः। अव्यो वारे परिप्रियो हरिर्वनेषु सीदति। रेभो मनुष्यते मती। स वायुमिन्द्रमश्विना साकं मदेन गच्छति। रणायो अस्य धर्मभिः। आमित्रावरुणा भगं मध्वः पवन्त ऊर्मयाः। विदाना अस्य शक्मभिः। अस्मभ्यं रोदसी रजिं मध्वो वाजस्य सातये। श्रवो वसूनि सञ्चितम्। एते सोमा अभिप्रियमिन्द्रस्य काममक्षरन्। वर्धन्तो अस्य वीर्यम्। पुनानासष्टमोषधो गच्छन्तो वायुमश्विना। तेनो धान्तु सुवीर्यम्। इन्द्रस्य सोमराधसे पुनानो हार्दिचोदय। ऋतस्य योनिमासदम्। मृजन्ति द्वादशक्षिपो हिन्वन्ति सप्तधीतयाः। अनुविप्रा अमादिषुः। देवेभ्यस्त्वामदायकं सृधानमतिमेष्याः सङ्गोभिर्वासयामसि। पुनानः कदशेष्वावस्त्राण्यरुषो हरिः परिगव्यान्यव्यता। मघो न आपवस्वनो देहि विश्वा अपद्विषाः इन्दो सखायमाविशा। वृष्टिं दिवः परिस्रवद्युम्नं पृथिव्या अधि सहो नः सोमपृत्सुधाः। नृचक्षसं त्वा वयमिन्द्रपीतं स्पर्विदम् भक्षीमहि प्रदामिषम्। परिप्रिया दिवः कविर्वयांसि नप्त्योर्हितः सुवानो याति कविक्रतुः। प्रप्रक्षया जपन्यसे जनाय जुष्टो अद्रुहे वीत्यर्षतनिष्ठया। ससो निर्मातराशुचिर्जातो जाते अरोचयत् महान् महीवृता वृथा। स सप्तधीतिभिर्हितो नद्यो अजिन्वदद्रुहाः या एकमक्षिवा पृथुः ता अभिसन्तमस्तृतं महे युवा नमादधुः। इन्दुमिन्द्रतवौ व्रते अभिवह्निरमर्त्यः सप्त पश्यति वा बहिः कृविर्देवीरतर्पयत्। अवाकल्पेषु नः पुमस्तमांसि सोमयोध्या तानि पुनानजङ्घनः। नूनव्यसे नवीयसे सूक्ताय साधया पथः प्रत्नवद्रोचयारुचाः। पवमानमहिश्रवो गामश्वं रासि वीरवत् सना मेधां सना स्वाहा। प्रस्वानासो रथा इवार्वन्तो न श्रवस्य वाः सोमासो राजे अक्रमुः। हिन्वानासो रथा इव दधन्विरेगभस्त्योः भरासः कारिणामिव। राजा नो न प्रशस्तिभिः सोमासो गोभिरञ्जते यज्ञो न सप्तधातृभिः। परिसुवानास इन्दवो मदाय बर्हणा गिरा सुता अर्षन्ति धारया। आपानासो विवस्वतो जनन्त उषसो भगम् सूरा अन्वं वितन्वते। अपद्वारामतीनां प्रत्नारण्वन्ति कारवाः वृष्णो हरस आजवाः। समीचीना स आसते होतारः सप्तजामयः पदमेकस्य पिप्रतः। नाभानाभिन्न आदते चक्षुश्चित्सूर्ये स च कवेरपत्यमादुहे। अभिप्रिया दिवस्पदमध्वर्युभिर्गुहाहितं सूरः पश्यति चक्षसा। उपास्मै गायता नरः पवमानायेन्दवे। अभिदेवाँ इयक्षते। अभिते मधुना पयोऽथर्वाणो अशिश्रयुः। देवं देवाय देवयू। स नः पवस्वशङ्गवेशञ्जनाय समर्पते। सम्राजन्नोषधीभ्यः। बभ्रवेणुस्वतवसे ऋणायति विस्पृशे। सोमाय गाथमर्चत। हस्तच्युतेभिरत्रिभिः सुतं सोमं पुनीतना। मधावधावता मधु। नमसेदुपसीदत दध्नेदभिश्रीणीतना। इन्दुमिन्द्रे दधातना। अमित्रः वितर्षणिः पवस्व सोमशङ्गवे। देवेभ्यो अनुकामकृत्। इन्द्राय सोमपातवे मदाय परिषिच्यसे। मनश्चिन्मनसस्पतिः। पवमानसुवीर्यं रजिं सोमरिरीहिणः। इन्दविन्द्रेण नो युजा। सोमा असृग्रमिन्दवः सुताऋतस्य सादने। इन्द्राय मधुमत्तमाः। अभिविप्रा अनूषत गावो वत्सन्नमातराः। इन्द्रं सोमस्य पीतये। मदच्युच्छेति सादने सिन्धोरोर्मा विपश्चित्। सोमो गौरी अधिश्रितः। दिवो नाभा विचक्षणो व्योवारे महीयते। सोमो यः सुक्रतुः कविः। यः सोमः कलशेष्वाँ अन्तः पवित्र आहितः। तमिन्दुः परिषस्वजे। प्रवाचमिन्दुरिष्यति समुद्रस्याधिविष्टपि। जिन्वन् कोशं मधुश्च्युतम्। नित्यस्तोत्रो वनस्पतिर्धीनामन्तः स भर्तुघाः। हिन्वानो मानुषायुगा। अभिप्रिया दिवस्पदा सोमो हिन्वानो अर्षति। विप्रस्य धारया कविः। आपवमानधारय रजिं सहस्रवर्चसम्। अस्मे इन्दो स्वाभुवम्। ॐ शतधारमुत्समक्षीयमाणं विपश्चितं पितरं वक्त्वानाम्। मेळिं मदन्तं पित्रोरुपस्थेतं रोदसी पिपृतं सत्यवाचम्। ऋचो अक्षरे परमेभ्यो मन्यस्मिन् देवा अधिविश्वे निषेदुः। यस्तन्न वेद किमृचा करिष्यति य इत्तद्विदुस्त इमे समासते। हरिः ॐ।